अथ आचार्य अमित गती विरचित भावना द्वात्रिंशतिका सामायिक पाठम। सत्वेषु मैत्रीं गुणिषु प्रमोदं क्लिष्टेषु जीवेषु कृपापरत्वं माध्यस्थभावं विपरीतवृत्तौ सदा ममात्मा विदधातु देव शरीरतः कर्तुमनन्तशक्तिं विभिन्नमात्मानमपास्तदोषं जिनेन्द्रकोशादिव खड्गयष्टिं तव प्रसादेन ममास्तु शक्तिः दुःखे सुखे वैरिनिबन्धुवर्गे योगे वियोगे भवनेव नेवा निराकृताशेषममत्वबुद्धेः समं मनो मेस्तु सदापि नाथ मुनीशलीनाविव कीलिताविव स्थिरौ निखाताविव बिम्बिताविव पादौ त्वदीयौ मम तिष्ठतां सदा तमोधुनानौ हृदि दीपकाविव एकेन्द्रियाद्या यदि देवदेहिनः प्रमादतः सञ्चरता इतस्ततः क्षता विभिन्ना मिलिता निपीडितास्तदस्तु मिथ्या दुरनुष्ठितं तदा विमुक्तिमार्गप्रतिकूलवर्तिना मया कषायाक्षवशेन दुर्धिया चारित्रशुद्धेर्यदकारिलोपनं तदस्तु मिथ्या मम दुष्कृतं प्रभो विनिन्दनालोचनगर्हनैरहं मनोवचः कायकषायनिर्मितं निहं निपापं भवदुःखकारणं भिषग्विषं मन्त्रगुणैरिवाखिलम् अतिक्रमं यद्विमतेर्व्यतिक्रमं जिनातिचारं सुचरित्रकर्मणः व्यधामनाचारमपि प्रमादतः प्रतिक्रमं तस्य करोमि शुद्धये क्षतिं मनः शुद्धिविधेरतिक्रमं व्यतिक्रमं शीलव्रतेर्विलङ्घनं प्रभोतिचारं विशेषु वर्तनं वदन्त्यनाचारमिहातिसक्ततां यदर्थमात्रापदवाक्यहीनं मया प्रमादाद्यदि किञ्चनोक्तं तन्मे क्षमित्वा विदधातु देवी सरस्वती केवलबोधलब्धिं बोधिः समाधिः परिणामशुद्धिः स्वात्मोपलब्धिः शिवसौख्यसिद्धिः चिन्तामणिं चिन्तितवस्तुदाने त्वां वन्दमानस्य ममास्तु देवी यः स्मर्यते सर्वमुनीन्द्रवृन्दैर्यः स्तूयते सर्वनरामरेन्द्रैः योगीयते वेदपुराणशास्त्रैः स देवदेवो हृदये ममास्तां यो दर्शनज्ञानसुखस्वभावः समस्तसंसारविकारबाह्यः समाधिगम्यः परमात्मसंज्ञः स देवदेवो हृदये ममास्तां निषूदते यो भवदुःखजालं निरीक्षते यो जगदन्तरालं योऽन्तर्गतो योगी निरीक्षणीयः स देवदेवो हृदये ममास्तां विमुक्तिमार्गप्रतिपादको यो जन्ममृत्यो व्यसनाद्यतीतः त्रिलोकलोकी विकलोकलङ्कः स देवदेवो हृदये ममास्तां क्रोडीकृताशेषशरीरिवर्गा रागादयो यस्य न सन्ति दोषाः निरिन्द्रियो ज्ञानमयो न पायः स देवदेवो हृदये ममास्तां यो व्यापको विश्वजनीनवृत्तेः सिद्धो विबुद्धो धृतकर्मबन्धः
ध्यातो ध्वनिते सकलं विकारं सदेव देवो हृदये ममास्तां न स्पृश्यते कर्मकलङ्कदोषैः यो ध्वान्तसङ्घैरिव तिग्मरश्मिः निरञ्जनं नित्यमनेकमेकं तं देवमाप्तं शरणं प्रपद्ये विभासते यत्र मरीचिमाली न विद्यमाने भुवनावभासि स्वात्मस्थितं बोधमयप्रकाशं तं देवमाप्तं शरणं प्रपद्ये विलोक्यमाने सति यत्र विश्वं विलोक्यते स्पष्टमिदं विविक्तं शुद्धं शिवं शान्तमनाद्यनन्तं तं देवमाप्तं शरणं प्रपद्ये येन क्षता मन्मथमानमूर्छा विषादनिद्रा भयशोकचिन्ताः क्षतो न लेनेव तरुप्रपञ्चस्तं देवमाप्तं शरणं प्रपद्ये न संस्तरोष्मा न तृणं न मेदिनी विधानतो नो फलको विनिर्मितः यतो निरस्ताक्षकषाय विद्विषः सुधीभिरात्मैव स्वनिर्मलो मतः न संस्तरो भद्रसमाधिसाधनं न लोकपूजा न च सङ्घमेलनं यतस्ततोऽध्यात्मरतो भवानिशं विमुच्य सर्वामपि बाह्यवासनां न सन्ति बाह्या मम केचनार्था भवामि तेषां न कदाचनाहम् इत्थं विनिश्चित्य विमुच्य बाह्यं स्वस्थः सदा त्वं भव भद्रमुक्त्यै आत्मानमात्मन्यवलोकमानस्त्वं दर्शनज्ञानमयो विशुद्धः एकाग्रचित्तः खलु यत्र तत्र स्थितोऽपि साधुर्लभते समाधिम् एकः सदा शाश्वतिको ममात्मा विनिर्मलः साधिगमस्वभावः बहिर्भवासन्त्यपरे समस्ता न शाश्वतः कर्मभवाः स्वकीयाः यस्यास्ति नैक्यम् अपुषापि सार्धं तस्यास्ति किं पुत्रकलत्रमित्रैः पृथक् कृते चर्मणि रोमकूपाः कुतो हि तिष्ठन्ति शरीरमध्ये संयोगतो दुःखमनेकभेदं यतोष्णुते जन्मवने शरीरे ततस्त्रिधासौ परिवर्जनीयो ईयासुना निर्वृतिमात्मनीनां सर्वं निराकृत्य विकल्पजालं संसारकान्तारनिपातहेतुं विविक्तमात्मानमवेक्षमानो निलीयसे त्वं परमात्मतत्त्वे स्वयं कृतं कर्म यदात्मना पुरा फलं तदीयं लभते शुभाशुभं परेण दत्तं यदि लभ्यते स्फुटं स्वयं कृतं कर्म निरर्थकं तदा निजार्जितं कर्म विहाय देहिनो न कोऽपि कस्यापि ददाति किञ्चन विचारयन्नेव मनन्यमानसः परो ददातीति विमुञ्चषेमुषिं यहि परमात्मामितगतिवन्द्यः सर्वविविक्तो भृशमनवद्यः शश्वदधीतो मनसि लभन्ते मुक्तिनिकेतं विभववरं ते इति 32वृत्तैः परमात्मानमीक्षते योऽनन्यगतचेतस्को यात्यसौ पदमव्ययम्।